मम प्रियाः देशवासिनः नमस्कारः। मन की बात इति कार्यक्रमे पुनरेकवारं भवतां सर्वेषां भूयो भूयः स्वागतम्। इदं पञ्चनवतितमम् उपाख्यानं वर्तते। वयम् अतिरङ्गसा मन की बात इति कार्यक्रमस्य शतकं प्रति अग्रेसरामः। कार्यक्रमोऽयं मम कृते 30,000,000,000 देशवासिभिः संयोजनस्य अन्यतममाध्यमत्वेन वर्तते। प्रत्येकमपि उपाख्यानात् प्राक् ग्रामेभ्यः नगरेभ्यः च प्राप्तानां बहूनां पत्राणां पठनम्, आबालवृद्धानां श्रव्यसन्देशानां श्रवणम् एतत् मम कृते आध्यात्मिकानुभवसदृशं भवति। सखायः, अद्यतनकार्यक्रमस्य आरम्भम् अहं विशिष्टोपहारस्य चर्चया कर्तुम् इच्छामि। तेलङ्गानाराज्यस्य राजन्ना सिर्सिल्ला जनपदे कश्चन भ्राता तन्तुवायः अस्ति, येल्धी हरिप्रसाद गारुः। सः स्वहस्ताभ्यां G20 इत्यस्य प्रतीकचिह्नं प्रवाय मां प्रेषितवान्। एतत् उत्कृष्टम् उपायनं दृष्ट्वा अहं स्तब्धः एव जातः। हरिप्रसादवर्यः स्वकलायाम् एतावतीं सिद्धहस्तताम् आवहति येन सः सर्वेषाम् अपि ध्यानम् आकर्षयति। हरिप्रसादवर्यः हस्तेन उतेन G20 इत्यस्य प्रतीकचिह्नेन सह एकं पत्रम् अपि मह्यं प्रेषितवान्। सः एतस्मिन् लिखति यत् अग्रिमवर्षे G20 शिखरसम्मेलनस्य आतिथ्यं भारताय अत्यन्तं गौरवविषयः अस्ति। देशस्य एतस्याम् उपलब्धेः प्रसन्नतायां तेन G20 इत्यस्य एतत् लोगो इति प्रतीकचिह्नं स्वहस्ताभ्यां निर्मितम्। वयनस्य एताम् अद्भुतां प्रतिभां सः स्वपित्रा न्यासरूपेण प्राप्नोत्। अद्य च सः पूर्णमनोयोगेन एतत् कर्म निरतः भवति। सखायः, कतिपयदिनेभ्यः पूर्वम् एव G20 इत्यस्य प्रतीकचिह्नम् अथ च भारतस्य अध्यक्षताजालपुटं प्रारब्धुम् अहं सौभाग्यं प्राप्तवान्। एतस्य प्रतीकचिह्नस्य चयनं लोकस्पर्धया जातम्। यदा हरिप्रसाद गारू द्वारा प्रेषितम् एतत् उपायनं प्राप्तवान् तदा मम मनसि कश्चन विचारः उदितः। तेलङ्गाना राज्यस्य कस्मिंश्चित् जनपदे स्थितः जनः अपि G20 प्रभृति शिखर सम्मेलनैः सह आत्मानं कथं युक्तम् अनुभवति इति दृष्ट्वा अहम् अत्यन्तं प्रसन्नताम् अन्वभवम्। अद्य हरिप्रसाद गारू प्रभृतयः अन्ये जनाः मां पत्रं प्रेषितवन्तः, लिखितवन्तः च यत् देशाय एतावतः बृहतः शिखर सम्मेलनस्य अध्यक्षं निर्वोढुम् अवसरः लब्धः, येन अस्मदीयं चेतः अत्यन्तं प्रफुल्लितम् अस्ति। अहं भवतां समक्षं पुणे वास्तव्यस्य सुब्बाराव चिल्लारा महोदयस्य, कोलकाता वास्तव्यस्य तुषार जगमोहनस्य च सन्देशानामपि उल्लेखं करिष्यामि। एताभ्यां G20 अधिकृत्य भारतेन कृताः सक्रियप्रयासाः अत्यन्तं प्रशंसिताः। सखायः, G20 इत्यस्य विश्वजनसङ्ख्यायां प्रतिशतं 66 वर्ल्ड ट्रेड इत्यस्मिन् प्रतिशतं 75 अथ च विश्वस्य सकल गृहोत्पादेषु प्रतिशतं 85 सहभागिता अस्ति। भवन्तः कल्पनां कर्तुं शक्नुवन्ति, भारतम् अधुनारभ्य दिनत्रयानन्तरम् अर्थात् डिसेम्बर मासस्य प्रथमतारिकायाम् एतावतः बृहतः सामर्थ्यवतः समूहस्य अध्यक्षतां करिष्यति। भारताय प्रत्येकं भारतवासिने च अयं कश्चन महान् अवसरः समागतः। एषः एतदर्थम् अपि विशिष्टतां भजते यतः एतत् दायित्वं भारतेन स्वातन्त्र्यस्य अमृतकाले अवाप्तम् अस्ति। सखायः, एतस्मिन् काले G20 इत्यस्य अध्यक्षता कश्चन प्रमुखावसरत्वेन अस्मत् समक्षं समुपस्थिता अस्ति। वयम् एतस्य अवसरस्य पूर्णतया उपयोगं कुर्वन्तः ग्लोबल गुड इति विश्वकल्याणं प्रति दत्तचित्ताः भवाम। शान्तिः भवतु, एकता वा, पर्यावरणविषयकः संवेदनशीलयुतः विषयः स्यात्, आहोस्वित सतत विकासः।
भारते एतेषां समाह्वानानां समाधानम् अस्ति। वयं वन अर्थ वन फैमिली वन फ्यूचर अर्थात एका पृथ्वी एकः कुटुम्बः एकं भविष्यमिति यत् केन्द्र विषयम् उपस्थापितवन्तः तेन वसुधैव कुटुम्बकम् इत्यस्मै अस्माकीना प्रतिबद्धता परिलक्ष्यते। वयं सर्वदा उद्घोषयामः ओम सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मंगलं भवतु। ओम शांति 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 अर्थात सर्वेषां कल्याणं भवेत्, सर्वे शान्तिं प्राप्नुयुः, सर्वे पूर्णतां प्राप्नुवन्तु, अथ सर्वेषां मंगलम् अभीष्टं च भवेत्। आगामिषु दिनेषु देशस्य विभिन्न भागेषु G20 इत्यनेन सम्बद्धाः अनेके कार्यक्रमाः आयोजयिष्यन्ते। एतस्मिन् अवधौ विश्वस्य विभिन्नेभ्यः भागेभ्यः आगताः जनाः भवतां राज्येषु आगमनस्य अवसरं प्राप्स्यन्ति। अहं विश्वसिमि यत् भवन्तः स्वक्षेत्रस्य संस्कृतेः विविधान् विशिष्टान् वर्णयुतान् विषयान् विश्वस्य पुरतः आनेष्यन्ति। अथ एतत् अपि भवद्भिः अवश्यं स्मरणीयं यत् G20 इत्यस्मिन् आगम्यमानाः जनाः एतस्मिन् क्रमे प्रतिनिधिरूपेण आगताः, परं भविष्यति काले एतेव पर्यटकाः अपि भविष्यन्ति। मम कश्चन आग्रहः इतोपि अस्ति। विशेषरूपेण मम युवमित्रेभ्यः हरिप्रसाद गारुवत् एव भवन्तः अपि कथञ्चिदपि यस्मिन् कस्मिन् वा रूपेण G20 इत्यनेन अवश्यं युक्ताः भवेयुः। वस्त्रे G20 इत्यस्य भारतीयं प्रतीकचिह्नम् अत्यन्तं रोचकतया विशिष्टस्वरूपेण निर्मितं मुद्रितं च भवितुम् अर्हति। अहं विद्यालयान्, महाविद्यालयान्, विश्वविद्यालयान् च प्रति अपि आग्रहं करोमि यत् ते स्वीयेषु केन्द्रेषु G20 सम्बद्धाः चर्चाः, परिचर्चाः, स्पर्धाः च आयोजयेयुः। भवन्तः G20.in इत्येतस्मिन् जालपुटं यदा द्रक्ष्यन्ति तदा स्वरुच्यनुसारं तत्र यथेष्टं सामग्रीः प्राप्स्यन्ति। मम प्रियाः देशवासिनः, नवंबर मासस्य 18 दिने समग्र देशेन नभः क्षेत्रे काचित् नूतनेतिहासरचना प्रत्यक्षं दृष्टा। एतस्मिन् दिने भारतेन स्वीयः तादृशः प्रथमः प्रक्षेपकः अन्तरिक्षं प्रति प्रेषितः, यः भारतस्य नैजक्षेत्रसमवायेन निर्मितः, सिद्धः च कृतः। एतस्य प्रक्षेपकस्य नाम अस्ति विक्रम-S इति। श्रीहरिकोटातः स्वदेशिनभः क्षेत्रीयस्य नवोद्योगस्य एतेन प्रथमप्रक्षेपकेण यदा ऐतिहासिकम् उड्डयनम् आरब्धं तदा प्रत्येकं भारतीयस्य मस्तकः गर्वमयः उन्नतः च जातः। सखायः विक्रम-S इत्याख्यः प्रक्षेपकः प्रभूतप्रतिभाभिः युक्तः अस्ति। अन्य प्रक्षेपकाणाम् अपेक्षया एतस्य भारः अपि न्यूनः अस्ति, अथ च मूल्यम् अपि। एतस्य निर्मितिव्ययः अन्तरिक्षाभियानेन सम्बद्धेभ्यः अन्यदेशेभ्यः क्रियमाणव्ययात् अपि अत्यल्पः अस्ति। अल्पमूल्येन विश्वस्तरीयमानाङ्कने नभः प्रविधौ च अधुना भारतस्य अभिज्ञानं सर्वत्र जातम्। एतस्य प्रक्षेपकस्य निर्माणे इतोपि एकस्य आधुनिकप्रविधेः प्रयोगः जातः। भवन्तः एतत् ज्ञात्वा आश्चर्यान्विताः भविष्यन्ति यत् एतस्य प्रक्षेपकस्य कतिपयाः महत्वपूर्णाः अंशाः 3D मुद्रणेन निर्मिताः सन्ति। सत्यम् एव विक्रम-S इत्यस्य प्रथमप्रक्षेपणस्य प्रारम्भ इति यत् नाम दत्तं तत् अत्यन्तं योग्यतमं प्रतिभाति। एतत् हि भारते नैजनभक्षेत्राय नवयुगोदयस्य प्रतीकभूतम् अस्ति। देशे आत्मविश्वासभरितस्य कस्यचित् नवयुगस्य आरम्भः अस्ति। भवन्तः कल्पनां कर्तुं शक्नुवन्ति ये बालाः कदाचित् हस्तेन कर्गदस्य वायुयानं निर्माय डाययन्ति स्म, ते अधुना भारते एव वायुयान निर्माणाय अवसरं प्राप्तवन्तः।
भवन्तः कल्पनां कर्तुं शक्नुवन्ति यत् ये बालाः कदाचित् चन्द्रतारकान् दृष्ट्वा आकाशे आकृतीः निर्मान्ति स्म तेभ्यः अधुना भारते एव प्रक्षेपकनिर्माणाय अवसरः प्राप्यते। नभः क्षेत्रं यदारभ्य नैजसमवायेभ्यः उद्घाटितं तदारभ्य यूनां स्वप्नाः अपि साफल्यं प्राप्नुवन्ति। प्रक्षेपकान् निर्मान्तः एते युवानः कदाचित् कथयन्ति स्काई इज नॉट द लिमिट, अर्थात् आकाशः न खलु सीमितः। सखायः भारतं नभः क्षेत्रे स्वीयां सफलतां स्वप्रतिवेशि देशेन सह अपि सहकुर्वद् अस्ति। ह्यः एव भारतेन एकः उपग्रहः प्रक्षेपितः यस्य निर्माणं भारत भूटानाभ्यां मिलित्वा कृतम् अस्ति। एषः उपग्रहः उत्कृष्टानि चित्राणि प्रेषयिष्यति येन भूटानदेशः स्वप्राकृतिक संसाधनानां प्रबन्धने सहायतां प्राप्स्यति। एतस्य उपग्रहस्य प्रक्षेपणं भारत भूटानयोः परस्परं दृढसम्बन्धानां प्रतिबिम्बत्वेन अस्ति। सखायः भवद्भिः अवधानं कृतं स्यात् विगतेषु मन की बात कार्यक्रमाङ्केषु वयं नभसः प्रविधेः नवाचारस्य च विषये बहुचर्चां कृतवन्तः। एतस्य द्वे प्रमुखे कारणे, प्रथमं तु एतत् यत् अस्माकं युवानः एतस्मिन् क्षेत्रे अत्युत्कृष्टं कार्यं कुर्वन्तः सन्ति। ते बृहत् चिन्तयन्ति, महच्च प्राप्नुवन्तः सन्ति। अधुना ते लघु लघु उपलब्धिभिः सन्तुष्टा न भवितुम् अर्हन्ति। द्वितीयं कारणम् एतत् यत् नवाचारस्य मूल्यनिर्मितेः च रोमाञ्चयुतायां यात्रायां ते स्वकीयान् अन्ययुवसहयोगिनः नवोद्योगान् च उत्साहयन्तः सन्ति। सखायः यदा वयं प्रविधिसम्बद्धानां नवाचाराणां विषये वदन्तः स्म तदा ड्रोन्स् इति नभोयन्त्राणि कथं विस्मर्तुं शक्नुमः। नभोयन्त्रक्षेत्रे अपि भारतं तीव्रगत्या वर्धमानम् अस्ति। कतिपयदिनानि पूर्वं वयं दृष्टवन्तः यत् कथं हिमाचलप्रदेशस्य किन्नौर जनपदे नभोयन्त्रे सेवफलानाम् आयातः कृतः। किन्नौरः हिमाचलस्य सुदूरस्थितः जनपदः, अथ च एतस्मिन् ऋतौ अतिहिमपातः भवति तत्र। एतावति हिमपाते किन्नौरः नैकसप्ताहपर्यन्तं राज्यस्य अन्यप्रभागेभ्यः प्रायः सम्पर्करहितः भवति। एतस्याम् अवस्थायां ततः सेवफलानाम् आनयनमपि तावत् एव कठिनं भवति। अधुना नभोयन्त्रीयप्रविधिना हिमाचलस्य स्वादिष्टानि किन्नौरस्थानि सेवफलानि जनानां सविधे शीघ्रं प्राप्स्यन्ति। अनेन अस्माकं भ्रातृभगिनीतुल्यानां कृषकाणां व्ययः नूनः भविष्यति। सेवफलं यथा समयम् आपणानि प्राप्स्यति, सेवफलानि न्यूनमात्रायां नष्टानि भविष्यन्ति। सखायः अद्य अस्माकं देशवासिनः स्वीयै नवाचारैः तादृशं सर्वमपि सम्भवं कुर्वन्तः सन्ति यस्य कल्पनां कर्तुमपि पूर्वम् अवसरः नैव आसीत्। एतद्दृष्ट्वा कः न भवेत् प्रसन्नः। एतेषु वर्षेषु अस्माकं देशेन उपलब्धीनां काचन दीर्घा यात्रा कृता। अहं पूर्णतया विश्वसिमि यद् वयं भारतीयाः विशेषरूपेण च अस्माकं युवसन्ततिः अधुना स्थगिता नैव भविष्यति। प्रियाः देशवासिनः, अहं भवतां कृते एकं लघु ध्वन्यङ्कनं श्रावयामि। वैष्णवजन तो तेने कहिए जे पीर पराई जान रे। वैष्णवजन तो तेने कहिए जे पीर पराई जान रे। पर दुखे उपकार करे तो ये मन अभिमान नान रे। भवन्तः सर्वे अपि एतद् गीतं कुत्रचित् अवश्यं श्रुतवन्तः स्युः, यतः एतत् बापूवर्यस्य हृद्यं गीतम् अस्ति। परन्तु यदि अहं कथयामि यद् एतस्मिन् स्वरसंयोजकः गायकः ग्रीस् देशीयः अस्ति तर्हि भवन्तः आश्चर्यान्विताः अवश्यं भविष्यन्ति। एतेन च भवन्तः गर्वान्विताः अपि भविष्यन्ति। एतस्य गीतस्य गानकर्ता ग्रीस् देशीयः गायकः अस्ति कॉन्स्टन्टिनोस्
कलैटिस्जीस् इति। गान्धीवर्यस्य सार्धैकशततम जन्मजयन्त्यवसरे आयोजिते समारोहे सः एतत् अगायत्। परम् अद्य अहं तदीय चर्चां केनापि कारणेन कुर्वन् अस्मि। तस्य मनसि भारतं, भारतीय संगीतं प्रति अद्भुतः उत्साहः अस्ति। भारते तदीया प्रीतिः एतावती अस्ति यतः गतेषु 42 वर्षेषु सः प्रायः प्रतिवर्षं भारतम् आगतः। तेन भारतीय संगीतस्य उद्भवस्य, विभिन्नानां भारतीय वाद्ययन्त्राणां, विविध प्रकारकाणां रागानां, रस ताल इत्यादिभिः सह विभिन्न संगीत परम्पराणाम् अपि अध्ययनं कृतम्। तेन भारतीय संगीतस्य अनेकेषां महद्विभूतीनां योगदानस्य अध्ययनं कृतम्। भारतस्य पारंपरिक नृत्य पद्धतीनां विभिन्न पक्षाः तेन अत्यन्तं निकषा अवगताः सन्ति। भारत संबद्धान् एतान् विभिन्नान् अनुभवान् सः एकस्मिन् पुस्तकरूपेण उत्तमतया संयोज्य उपस्थापितवान्। इंडियन म्यूजिक नामके तदीये पुस्तके प्रायः 6,700 चित्राणि सन्ति। एतेषु अधिकांश चित्राणि तेन स्वीयं कर्षितानि सन्ति। अपरदेशेषु भारतीय संस्कृतिम् अवलम्ब्य एतावान् उत्साहः, आकर्षणं च सत्यमेव प्रभूतम् आनन्दं जनयति। सखायः कतिपयेभ्यः सप्ताहेभ्यः अपरमेकं वृत्तम् अधिगतं यद्यस्मान् सर्वान् गर्वान्वितान् विदधाति। भवन्तः एतत् ज्ञात्वा प्रसन्नताम् अनुभविष्यन्ति यत् विगतेषु 8 वर्षेषु भारतात् वाद्ययन्त्राणां निर्यातः सार्ध-3 जातः। वैद्युत वाद्ययन्त्राणां वार्तां कुर्मः तु एतेषां निर्यातः 6 संवृद्धः। एतेन ज्ञायते यत् भारतीय संस्कृतये, संगीताय च उन्मादः विश्वे वर्धमानः अस्ति। भारतीय वाद्ययन्त्राणां सर्वतः बृहन्तः क्रेतारः USA, जर्मनी, फ्रांस, जापान, UK सदृशाः विकसितदेशाः सन्ति। अस्माकं कृते अयं सौभाग्यविषयः यद् अस्मदीये देशे कला, नृत्य, संगीतानाम् एतावान् समृद्धः अमूल्यनिधिः अस्ति। सखायः महान्तं मनीषिकविं भर्तृहरिं वयं तत्कृतये नीतिशतकाय जानीमः। एकस्मिन् पद्ये सः कथयति यत् कलाभिः, संगीतेन, साहित्येन च अस्माकं सम्पृक्तता एव मानवतायाः वास्तविकः परिचयः भवति। वास्तविकतायाम् अस्माकं संस्कृतिः एतत् मानवतायाः ऊर्ध्वं दिव्यतां यावत् नयति। वेदेषु सामवेदः तु अस्माकं विविध संगीतानां स्रोतः कथ्यते। मातुः सरस्वत्याः वीणा भवतु, भगवतः योगेश्वरस्य श्रीकृष्णस्य वंशी भवतु, उत भोलेनाथस्य डमरुवाद्यम्। अस्माकं दिव्यः देवाः अपि संगीतात् न भिन्नाः। वयं भारतीयाः प्रत्येकं वस्तुनि संगीतान्वेषणे सफलाः भवेम एव। भवतु सः नद्या प्रवाह शब्दः, वृष्टेः बिन्दवः भवन्तु, पक्षिणां कलरवः भवतु, उत भवतु वायोः गुञ्जितः स्वरः। अस्माकं सभ्यतायां संगीतं सर्वत्र समाविष्टम् अस्ति। एतत् संगीतं न केवलं शरीराय शान्तिं ददाति, अपितु मनः अपि आनन्दितं करोति। संगीतम् अस्माकं समाजम् अपि युनक्ति। यदि भांगड़ा अथ लावणी नृत्य विधायाम् उत्साहस्य, आनन्दस्य च भावः अस्ति तर्हि रवीन्द्र संगीतम् अस्माकम् आत्मतत्त्वम् आह्लादयति। समग्र देशस्य आदिवासिनां विभिन्न प्रकारयुताः संगीत परंपराः सन्ति। एताः अस्मान् परस्परं संयुज्य प्रकृत्या सह निवस्तुं प्रेरयन्ति। सखायः संगीतस्य अस्माकीनाभिः विधाभिः न केवलम् अस्माकं संस्कृतिः समृद्धा कृता, अपितु विश्वस्य संगीते स्वकीयम् अमरबिम्बम् अपि स्थापितम्। भारतीय संगीतस्य ख्यातिः विश्वस्य प्रतिकोणं प्रसृता अस्ति। अहं भवतः सर्वान् इतोपि एकं ध्वन्यङ्कनं श्रावयामि।
भवन्तः चिन्तयन्तः स्युः यद् गृहस्य पार्श्वे कस्मिंश्चित् मन्दिरे संकीर्तनं चलत् अस्ति, परम् एषः ध्वनिः अपि भवतः यावत् भारततः सहस्रमीलमितात् सुदूरस्थात् दक्षिण अमेरिकीयात् गुआना देशात् आगतः। नवदशे विंशे वा शताब्दे च प्रभूतसंख्यायाम् इतः जनाः गुआना देशं गताः आसन्। ते इतः भारततः नैक परम्पराः अपि आत्मना सह अनयन्त। उदाहरणरूपेण यथा वयं भारते होलिकोत्सवम् आचरामः, तथैव गुआनादेशे अपि होलिकोत्सवे वर्णः प्रभूतमात्रायां दृष्टिगोचरः भवति। यत्र रङ्गोत्सवस्य वर्णाः भवन्ति तत्रैव फगवा इत्यस्य सङ्गीतम् अपि भवति। गुआनादेशस्य फगवा इत्यत्र तत्र भगवता श्रीरामेण योगेश्वरेण श्रीकृष्णेन च सम्बद्धानां विवाहगीतीनां गानस्य एका विशेषपरम्परा अस्ति। एतानि गीतानि चौताल इति नाम्ना अभिज्ञायन्ते। एतानि तेन प्रकारेण लयेन उच्चस्वरेण च गीयन्ते यथा अस्मदीये देशे। न एतावदेव, गुआनादेशे चौताल स्पर्धा अपि भवति। एवमेव बहवः भारतीयाः, विशेषरूपेण पूर्वीय उत्तरप्रदेशस्य अथ च बिहारस्य जनाः फिजी इत्यत्र अपि गताः आसन्। ते पारंपरिक भजनानि कीर्तनानि गायन्ति स्म, यस्मिन् मुख्यरूपेण श्रीरामचरितमानसस्य दोहापद्यानि भवन्ति स्म। तैः फिजी इत्यत्र अपि भजन कीर्तन संबद्धाः नैके गणाः रचिताः। फिजी इत्यत्र रामायण मंडली इति नाम्ना अद्यापि 2,000 भजन कीर्तन गणाः सन्ति। मया तु अत्र कतिपयानि एव उदाहरणानि दत्तानि। यदि भवन्तः संपूर्ण विश्वे अवलोकयिष्यन्ति तर्हि भारतीय संगीत प्रेमिणां सूची अतीव दीर्घा अस्ति। मम प्रियाः देशवासिनः, वयं सर्वदा गर्वं कुर्मः यदस्माकं देशे विश्वस्य प्राचीनतमानां परम्पराणाम् उद्भवः वर्तते। अतः अस्माकं दायित्वम् अस्ति यद्वयं तासां परम्पराणां पारम्परिक ज्ञानस्य च संरक्षणं संवर्धनं चापि यथाशक्ति कुर्याम। यथा संभवं च तेषां तासां च अग्रेसारणम् अपि करणीयम्। एतादृशः एव प्रशंसनीयः प्रयासः अस्माकं पूर्वोत्तरस्य नागालैंड राज्यस्य कैश्चित् मित्रैः क्रियते। मया एषः प्रयासः अतीव रुचिकरः अनुभूतः। अतः मन की बात श्रोतृभ्यः अस्य सहभागीकरणार्थं चिन्तितम्। सखायः नागालैंड प्रदेशे नागा समाजस्य जीवनशैली, तेषां कला, संस्कृतिः, संगीतं च सर्वान् आकर्षयन्ति। एषः अस्माकं देशस्य गौरवपूर्णदायस्य महत्वपूर्णः अंशभूतः अस्ति। नागालैंडवासीनां जीवनं, कौशलानि च सन्धारणीय जीवनशैल्याः कृतेपि अतीव महत्वपूर्णानि सन्ति। एताः परम्पराः, कौशलानि च संरक्षितुं, भावी वंशपरम्परासु च प्रसारयितुं तत्रत्यैः जनैः एका संस्था विरचिता, यस्याः नाम लीडिक्रोयू इत्यस्ति। नागा संस्कृते येपि मनोहर अंशाः शनैः शनैः लुप्तप्रायाः आसन्, लीडिक्रोयू संस्था तेषां पुनरुत्थानस्य कार्यं कृतवती। उदाहरणार्थं नागालोक संगीतं स्वतः एव अतीव समृद्धविधात्वेन अस्ति। अनया संस्थया नागा संगीत पुटकानां प्रवर्तनम् आरब्धम्। आसाम्प्रतम् एतादृशानि 3 पुटकानि प्रस्तुतानि सन्ति। एते जनाः लोक संगीत, लोक नृत्य संबद्धाः कार्यशालाः अपि आयोजयन्ति। युवभ्यः एतेषु विषयेषु प्रशिक्षणम् अपि उपपाद्यते। सहैव च युवानः पारंपरिक नागालैंड शैल्याः वस्त्रनिर्माणं, सौचिकं वयनं च प्रशिक्षन्ते। पूर्वोत्तरे वेणुतः अपि बहुविध उत्पादाः क्रियन्ते। अभिनवसन्तते युवानः वेणुत्पाद निर्माणम् अपि शिक्षन्ते। एतेन यूनां स्वीय संस्कृत्या योजनं तु भवत्येव, सहैव तेषां कृते नूतनाः वृत्त्यवसराः अपि सृज्यन्ते। नागालोक संस्कृतेः विषये जनाः अधिकाधिकं जानन्तु इत्यस्य कृतेपि लीडिक्रोयू जनाः प्रयतन्ते।
सखायः भवतां क्षेत्रे अपि एतादृशाः सांस्कृतिकविधाः परम्परा च स्युः। भवन्तः अपि स्वस्वक्षेत्रेषु एतादृशान् प्रयासान् कर्तुं शक्नुवन्ति। यदि भवतां संज्ञाने कुत्रचित् एतादृशः कोऽपि अद्वितीयः प्रयासः सम्पाद्यते तर्हि मया साकमपि तस्य विवरणम् अवश्यं संविभाजयन्तु। मम प्रियाः देशवासिनः, अस्माकं ग्रन्थेषु कथितं विद्याधनं सर्वधनप्रधानम् इति, अर्थात यदि कोऽपि विद्यादानं करोति तर्हि असौ समाजकल्याणे श्रेष्ठकार्यं निष्पादयति। शिक्षाक्षेत्रे प्रज्वलितः लघुदीपः अपि समग्र समाजं प्रकाशयितुं क्षमः भवति। अद्यत्वे अखिलदेशे एतादृशा बहवः प्रयासाः सम्पाद्यन्ते इति दृष्ट्वा मह्यम् अतीव आनन्दः भवति। उत्तरप्रदेशस्य राजधानी लखनऊतः 70-80 वा किलोमीटर दूरे हरदोय जनपदे बांसा ग्रामः अस्ति। अहम् अस्य ग्रामस्य जतिन ललित सिंहस्य विषये ज्ञातवान्, यः शिक्षायै रुचिं विवर्धयितुं प्रवृत्तः। जतिन महोदयेन वर्षद्वयपूर्वम् अत्र सामुदायिक पुस्तकालयः संसाधन केन्द्रं च स्थापितम्। तस्य केन्द्रे हिंदी आंग्ल साहित्यस्य, संगणक विधिशास्त्रस्य, अनेकासां सर्वकारीय परीक्षाणां च कृते सज्जीकरण संबद्धानि 3,000 पुस्तकानि उपपादितानि। अस्मिन् पुस्तकालये बालकानाम् अभिरुचेः अपि अवधानं कृतमस्ति। अत्र स्थापितानि हास्य पुस्तकानि भवेयुः, शैक्षिक क्रीडनकानि वा, बालकेभ्यः अतीव रोचन्ते। बालाः अत्र क्रीडनार्थं, नूतन ज्ञानार्जनार्थं च आगच्छन्ति। शिक्षा ऑफलाइन अर्थात साक्षात् भवेत्, ऑनलाइन वा। अस्मिन् केन्द्रे प्रायः 40 स्वयंसेवकाः छात्राणां मार्गदर्शने व्यापृताः वर्तन्ते। प्रतिदिनं ग्रामस्य प्रायः 80 छात्राः अस्मिन् पुस्तकालये अध्ययनार्थम् आगच्छन्ति। सखायः झारखण्डस्य संजय कश्यपः अपि निर्धनबालानां स्वप्नान् उन्नेतुं प्रयतते। स्वीयछात्रजीवने संजय महाभागः उत्तमपुस्तकानाम् अभावं साक्षात्कृतवान्। एवं सति असौ निश्चितवान् यत् पुस्तकाभावात् तस्य क्षेत्रस्य बालकानां भविष्यम् अन्धकारमयं न भवेत् इति। स्वीयेन एतेन अभियानेन अद्य असौ झारखण्डस्य अनेकेषु जनपदेषु बालकानां कृते पुस्तकालय पुरुषः सञ्जातः। संजय महोदयः यदा स्वीयवृत्तिम् आरभत तदेव आत्मनः जन्मस्थाने प्रथमं पुस्तकालयं स्थापितवान्। कार्यकाले यत्रापि तस्य स्थानान्तरणं भवति स्म तत्र तत्र निर्धनानाम् आदिवासी बालानां च शिक्षणार्थं पुस्तकालय स्थापनाया प्रयासः आरभ्यते स्म। एतत् कुर्वन् असौ झारखण्डस्य अनेकेषु जनपदेषु बालानां कृते पुस्तकालयान् स्थापितवान् अस्ति। पुस्तकालय स्थापनायाः तस्य अभियानम् अद्य सामाजिक आन्दोलनस्य रूपं गृह्णाति। संजय जी भवेत्, जतिन जी वा, तयोः एतादृशानां प्रयासानां कृते अहं तेषां विशेष प्रशंसां व्याहरामि। मम प्रियाः देशवासिनः, चिकित्सा विज्ञानेन, अनुसंधान नवाचारैः अपि च अत्याधुनिक प्रविध्या उपकरणैः च बहु प्रगतिः अधिगता अस्ति। परं केचन रोगाः अद्यत्वे अपि अस्माकं कृते महदाह्वानत्वेन वर्तन्ते। एतादृशः एव रोगाः मस्क्युलर डिस्ट्रोफी इत्याख्या स्नायुविकृतिः अस्ति। मुख्यतया एषः आनुवंशिकः रोगः अस्ति यः कस्मिन्नपि वयसि भवितुं शक्नोति। अनेन शरीरस्य स्नायवः दुर्बलाः भवितुम् आरभन्ते। रोगिणः कृते दैनन्दिन जीवनस्य सामान्यानाम् अपि कार्याणां सम्पादनं कठिनं जायते। एतादृशानां रोगिणां चिकित्सायै, परिचर्यायै च प्रभूतः सेवाभावः आवश्यकः भवति। हिमाचल प्रदेशस्य सोलन क्षेत्रे एतादृशं केन्द्रम् अस्ति यत् मस्क्युलर डिस्ट्रोफी रोगिणां कृते आशायाः नूतन किरणः जातः। अस्य केन्द्रस्य नाम मानव मन्दिरम् इत्यस्ति। एतत् इंडियन एसोसिएशन ऑफ मस्क्युलर डिस्ट्रोफी इत्यनेन सञ्चाल्यते। मानव मन्दिरं स्वीय नामानुसारेण मानव सेवायाः अद्भुतम् उदाहरणम् अस्ति। अत्र रोगिणां कृते ओपीडी इति बाह्यरोगी सेवा, प्रवेश सेवा च 3-4 वर्षपूर्वम् आरब्धा।
मानवमन्दिरे प्रायः 50 रोगिणां कृते शय्या सुविधा अप्यस्ति। फिजियोथेरेपी इति भौतिक चिकित्सा, इलेक्ट्रोथेरेपी इति विद्युत चिकित्सा, हाइड्रोथेरेपी इति जल चिकित्सया सह अत्र योग प्राणायामस्य साहाय्येन अपि रोगाणां निवारणं भवति। सखायः सर्वविधानाम् उच्च प्राविधिक सुविधानां माध्यमेन अस्मिन् केन्द्रे रोगिणां जीवने सकारात्मकं परिवर्तनमपि आनेतुं प्रयत्यते। मस्क्युलर डिस्ट्रोफी इति स्नायुविकृत्या सम्बद्धम् एकम् आह्वानम् एतस्य विषये जागरूकतायाः अभावः अपि अस्ति इति कृत्वा एतत् केन्द्रं न केवलं हिमाचलप्रदेशे अपि तु अखिलदेशे रोगिणां कृते जागरूकता शिबिराणाम् आयोजनम् अपि करोति। सर्वाधिकम् उत्साहास्पदं वृत्तमस्ति यत् एतस्याः संस्थायाः प्रबन्धनं मुख्यतया अनेन रोगेण पीडिताः एव सम्पादयन्ति। यथा समाजसेविका उर्मिला बाल्दी महाभागा इंडियन एसोसिएशन ऑफ मस्क्युलर डिस्ट्रॉफी इत्यस्य अध्यक्षा भगिनी संजना गोयल महाभागा अपि च अस्य संस्थाया संघटने प्रमुख योगदानकर्ता विपुल गोयलः चास्य संघस्य कृते अतीव महत्वपूर्णां भूमिकां निर्वहन्ति। मानवमन्दिरं चिकित्सालय सहशोध केन्द्र रूपेण विकासार्थम् अपि प्रयत्नान् करोति। एतेन अत्र रोगिणां कृते श्रेष्ठतरं निदानं संभविष्यति। अस्मिन् दिशि प्रयतमानान् सर्वानेव जनान् अहं हृदयेन प्रशंसे। सहैव स्नायुविकृतिं सम्मुखीकुर्वतां सर्वेषां जनानां कृते शुभकामनाः व्याहरामि। मम प्रियाः देशवासिनः, अद्य मन की बात अंतर्गतं वयं देशवासिनां येषां सृजनात्मकानां सामाजिकानां च कार्याणां चर्चां कृतवन्तः ते देशस्य ऊर्जायाः उत्साहस्य च उदाहरणानि सन्ति। अद्य प्रत्येकं देशवासी एकस्मिन् अन्यस्मिन् वा क्षेत्रे प्रत्येकं स्तरे देशस्य कृते किमपि भिन्नं कर्तुं प्रयतते। अद्यतनायाम् एव चर्चायाम् अस्माभिः दृष्टं यत् G20 सदृशे अन्ताराष्ट्रिय आयोजने अस्माकम् एकः तन्तुवाय सहचरः स्वोत्तरदायित्वम् अवगत्य तस्य पूर्तये अग्रे आगतः। तथैव कोऽपि पर्यावरणाय प्रयत्नान् करोति, कोऽपि जलाय कार्यं करोति। कियन्तः एव जनाः शिक्षा, चिकित्सा, विज्ञान प्रविधिभिः साकं संस्कृति परंपरा पर्यन्तम् असाधारणं कार्यं कुर्वन्ति। एवमस्ति यतो हि अद्य अस्माकं प्रत्येकं नागरिकः स्वकर्तव्यम् अवगच्छति। यदा कस्यचित् राष्ट्रस्य नागरिकेषु एतादृशी कर्तव्यभावना उद्भवति तदा तस्य सुवर्णमयं भविष्यत् स्वयमेव सुनिश्चितं जायते। तथा च देशस्य स्वर्णिम भविष्ये एव अस्माकं सर्वेषामपि स्वर्णिम भविष्यत् विद्यते। अहं पुनरेकवारं देशवासिनां स्वीयप्रयासान् प्रणमामि। आगामिनि मासे वयं पुनः मेलिष्यामः। तथा च एतादृशान् एव अनेकान् विविधान् उत्साहवर्धकान् च विषयान् नूनं चर्चयिष्यामः। नैजान् परामर्शान् विचारान् च अवश्यं प्रेषयन्तः भवेयुः भवन्तः। भवद्भ्यः सर्वेभ्यः भूयो भूयो धन्यवादाः।